हरि हिरण्यवर्णां हरिणीं सुवर्णरजतस्त्रजां चंद्राहिरण्यमयी लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनिम् यस्याहिरण्यविन्देयम् गामश्वम् पुरुपानहम् अश्वपूर्णारथमन्द्याम् हस्तिनादप्रबोधिनिम् श्रियं देवीमुपर्ये श्रीर्मा देवीर्जुषताम् कां सोरिमतां हिरण्यप्राक्का रामार्दा ज्वलन्ती तृप्तां तर्पयान्तिम् पद्ये स्थितां पद्मवर्णां तामिहोपरुये श्रियं चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मयि नश्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोथ बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पीपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतां नामिहोपहृदये श्रियं मनसः काममाकूतिवाचः सत्यमशीमहि पशूनां रूपन्मस्य मयि श्रीः श्रेयसां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम् श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्तिग्धानि चिक्लितवस मे गृहे निच देवी मातरं श्रियं वासव मे कुले आर्द्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्राहिरण्यमयीं लक्ष्मी जातवेदोम आवाह आर्द्रां यः करिणी यष्टिं सुवर्णा हेममालिनीं सूर्या हिरण्यमयी लक्ष्मीं जातवेदोम आवाह ताम आवह जातवेदो लक्ष्मी मनपागामिनीं यस्यां हिरण्यप्रभुतं गावो दास्यो श्वान विन्देयं पुरुषानहं
यः शुचिः प्रयतो भूत्वा जुहुयादाञ्जमन्वहम् सूक्तं पञ्चदर्शं च श्रीकामः सततं जपेत् पद्मानने पद्म उरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाभ्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे पद्मानने पद्मविपद्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्वादपद्यं मयि सन्निधत्सव पुत्रपौत्रधनं धानं हस्तश्वादिगवेरथम् प्रजानां भवसि माता आयुष्यन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमित्रो बृहस्पतिर्वरुणं धनमस्तु ते वैनतेयं सोमं पिब सोमं पिबलुवृत्रः सोमं धनस्य स्त्रोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मत्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धामाल्यं शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकारी प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवी माधवीं माधवं प्रियां लक्ष्मीं प्रियसखीं देवीं नवाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीं प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्य मा विधाच्छोभनामं महि धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वपादपद्यं मयि सन्निधत्स्व श्रिये जातश्रिय अनिवार्य श्रियं वयो जनीर्तुभ्यो दधातु श्रियं वसाना अमृत्वमायनं भजन्ति सद्यः सवितो विदध्युना श्रिय एवैनं तच्छ्रियामादघाति सन्ततमृचा वषटकृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एव वेदम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः।
शाम।